भवतु। अमृतो स्रवन्ति विप्राय दद्यात् कुलमोद्धरन्ति सावस्त्यादत्यधिर्यवचरणारविन्दे ध्यानपुष्पं समर्पयामि। अस्य श्री नमासुतेति मन्त्रैष्य प्रजापतिर्षि त्रिष्टुप्छन्द निरुतिर्देवता समस्याधन्वर्चन विनियोग ॐ नमः सुते निरुते तिग्मते जयं स्वयं विकृतामन्दतन्धमेत जमेन तन्दस्या सविधारोहमनेकाम् अद्धिरोहयेन अवाहयाम्यहं देवी गन्तं त्रैलोक्यमातर यस्य स्मरणमात्रेण सर्वपापविनाशन शक्त्यधीनवे नमः। अभयचरणारविन्दे ध्यानपुष्पं समर्पयामि। तथा जज्ञधेनवे पाद्यं नमः। हरिद्रावदकेन गोचतुष्टयपादं प्रक्षालन ॐ सर्वदेव निते मात सर्वदेव नमस्कृते पाद्यमे तत्सुखं स्पर्शं गृहाणते नमस्कृते यज्ञधेनवे पाद्यं नमः। अर्घ्यं सह आचमनकं सदा ॐ पूर्वस्व समस्याधनवे स्नानेन पौषा समस्याधनवे नमः। वस्त्रं समर्पयामि। ततः स्वप्नद्वयं रौप्यधूरा सुराणाञ्च चतुष्टय ताम्रपृष्ठं मुक्तपुच्छ कांस्यदेहि गृहाणमे जत्तिर्मयार्पितं दिव्या घण्टासामरमण्डित ग्रीवीयकं गृहाणत्वं धेनुतुभ्यं नमो नमः। गो सर्वाङ्गी गो आभूषणं समर्पयामि। ततः गो सर्वाङ्गी हरिद्रां रञ्जयामि। शृङ्गयो तैलं मार्जयामि। गृह्यतां सुरभिर्मातनौनित्यं दैववन्दिते समस्याधनवे नमः। शृङ्गयो तैलं रञ्जयामि। गोपादयो आलम्बकं समर्पयामि। गोशिरसि सिन्दूरं दर्शयामि। गोनेत्रे अञ्जनं रञ्जयामि। गोसर्वाङ्गे चन्दनं दर्शयामि। ॐ भूर्भुवस्सुः समस्याधनवे नमः। अक्षतं समर्पयामि। समस्याधनवे नमः। पुष्पाणि पौषा तथा गो अङ्गदेवतां सम्पूज्य इति गन्धपुष्पे गोशिरसि ब्रह्मणे नमः। ललाटे वसुधयाय नमः। शृङ्गेन्द्रमिन्द्रेभ्यो नमः। शृङ्गमध्ये दुर्गाय श्रीकुमाराभ्यां नमः। चक्षुषो शशिभास्कराभ्यां नमः। दन्ते मरुताय नमः। जिह्वायां सरस्वत्यै नमः। ओष्ठयो सन्ध्याय नमः। नासिकायां श्री नमः। रन्ध्रे भाविन्यै नमः। ग्रीवायां नीलकण्ठाय नमः। हृदये स्कन्दाय नमः। उदरे पृथिव्यै नमः। दक्षमनसे प्रजापतये नमः। वाममनसे नारायणाय नमः। पृष्ठे वैवस्वताय नमः। उच्छिष्टे नक्षत्रेभ्यो नमः। उरमध्ये राशिभ्यो नमः। उरुषु धर्माय नमः। ॐ भूर्भुवस्सुः जङ्घासु ब्रह्माय नमः। श्रोणिपदे पितृभ्यो नमः। भूङ्गारे चतुर्वेदेभ्यो नमः। क्षीरमध्ये गन्धर्वेभ्यो नमः। श्रोणिपदे पितृभ्यो नमः। लमाग्रे रश्मिभ्यो नमः। ॐ भूर्भुवस्सुः क्षीरमध्ये गन्धर्वाय नमः। क्षीराग्रे अप्सरेभ्यो नमः। लाङ्गली द्वादशादित्याय नमः। गोमयी महालक्ष्मी नमः। गोमूत्री गङ्गाय नमः। पयोधरे चतुर्सागरेभ्यो नमः। गो सर्वाङ्गी सर्वेभ्यो देवेभ्यो नमः। जगद्गेतो गणानि संस्कृत्य सर्वभारतजनज्ञ आरत्रिकाय नमः। अधिपतये विश्ववे नमः। सम्प्रतिग्रहिते जगद्धनवे नमः। आरती वंदापना करतो भगवती गोमाता सखी आरती उतारू गौ जननी की सखी आरती उतारू गौ जननी की गौ जननी गौ जननी की सखी आरती उतारू गौ जननी की कंचनधार कपूर की बात कपूर की बात मनोरमा की गौ जननी की सखी आरती उतारू गौ जननी की ब्रह्म। लोक. सखिगणताळ मृदंग बजावत मृदंग बजावत सुधा समुद्र पयोषिनी सखी आरती उतारू गौजमनी की सखी आरती उतारू गौजमनी की। जगत पूजा सुरभि जगत सुरभि जगत ब्रह्माणी की सखी आरती उतारू गौजमनी की सखी आरती उतारू गौजमनी की। विधि हरताल मृदंग बजावत मृदंग बजावत चिंतामणि वरदायिनी की सखी आरती उतारू गौजमनी की सखी आरती उतारू गौजमनी की। पुष्पांजलि गृहीत्वा प्रार्थयितं।